प्रियप्रेक्षकाः अत्र चतुर्ग्रहयोगविषयसम्बन्धिपाठमेव वयं चर्चां कुर्मः। अत्र चतुर्ग्रहयोगे केन्द्रग्रहाः आदित्यः, चन्द्रः, कुजः, शुक्रश्च भवति। तेषां योगात् जातः पुमान् कीदृशः भवति? अत्र एषः योगः सुयोगः एव भवति। भवन्तः श्लोकं पठन्तु प्रथमतः आदौ एव। आयोजितवाक् वृत्तिसुगभाक् निपुणोऽर्थसङ्ग्रहणशीलः विद्यासुधधारयुधः शशिकुजभृगुभास्करैः सहितैः। अतः श्लोकस्य सारांशः ईदृशरीत्या कल्याणवर्मा व्याख्यानं करोति। यदि योगे जातः चतुर्ग्रहयोगे जातः पुमान् कीदृशः भवति? सः आर्योजितवाग्वृत्तिः भवति। आर्योजितवाग्वृत्तिः अत्र श्लोकस्य अन्वयश्च आर्याणाम् उचितं वाग्वृत्तिः यस्य सः आर्योजितवाग्वृत्तिः। आर्याणां श्रेष्ठानाम् उचितं वाक् कथयन् अस्ति। सः श्रेष्ठानाम् उचितं वाक् समुचितं वाक् सः ब्रवीति सदसि समाजे। अधुना टेलिविषन् द्वारा च एषः नरः स्वस्य सङ्घस्य वक्ता भवति इत्यर्थः। पुनः सः सुगभाग् भवति, सुगं भजति इति सुगभाग्। अस्य भौतिकसुखस्य पूर्णतां लभते। पुनः सः अर्थसङ्ग्रहे निपुणः भवति। सः धनसम्पादने अत्यन्तं समर्थः भवति। सः ईदृशरीत्या सः धनं सम्पादयति च। पुनश्च सः विद्यासुधधारयुधः भवति। सः विद्यया सुधेन दाराभिः च युधः भवति। सः विद्याजाया सुधैः समन्वितः भवति। अतः एव अस्य योगः सुयोगः भवति। अत्र चतुर्णां ग्रहाणां फलं मिश्रफलं न। अत्र सर्वत्रापि एकस्य व्यक्तेः नरस्य अभिवृद्धिः सः समाजे कीदृशरीत्या उपरि आगच्छति इति पाठः एव कल्याणवर्मणा अत्र सूचितः अस्ति। धन्यवादः।